अङ्गं हरेः पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृता किल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेयाः सा मे श्रियं दिशतु सागरसम्भवाय विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदर सहोदर इन्दिराय आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्ये भवे मम भुजङ्गसयाङ्गनायाः कालाम्बुदालिललितो रसिकैटभारे दारादरे स्फुरति आतटिदङ्गनेव मातुः समस्तजगतां महनीयमूर्ति भद्राणि मे दिशतु भार्गवनन्दनाय बाह्वन्तरे मधुजितश्रितकौस्तुभेया हारावळीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाय प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजिमधुमादिनि मन्मदेन मय्यापते तदिह मन्दरवीक्षणार्धम् मन्दालसञ्चमकरालय कन्यकायाः दद्यादयानुपवनो द्रविणाम्बुधारा अस्मिन्न किञ्चन विहङ्गसिसौ विषण्णे दद्यादयानुपवनो द्रविणाम्बुधाराः अस्मिन्न किञ्चन विहङ्गसिसौ विषण्णे दद्यादयानुपवनो द्रविणाम्बुधारा अस्मिन्न किञ्चन विहङ्गसिसौ विषण्णे दुष्कर्मघर्ममपनीय चिराय दूरम् नारायणप्रणयिनी नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि ययादयाद्राः दृष्टा त्रिविष्टपपदं सुलभं लभन्ते दृष्टिप्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषीष्ट मम पुष्करविष्टराय गीर्देवदेति गरुडध्वजसुन्दरीति साकाम्बरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै सख्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नाळीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु
नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षी तद्वन्दनानि दुरितादरणोद्यतानि मामेव मातरनि संकलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्धसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवळतरां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम्। हस्तिभिः कनककुम्भमुखावसृष्ट सर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीम् अशेष लोकाधिनादगृहिणीम् अमृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम् अकिञ्चनानां प्रथमं पात्रमकृत्रिमं दयाय बिल्वाटवीमध्यलसः सरोजे सहस्रपत्रे सुखसन्निविष्टाम् अष्टापदाम्बोरुहपाणिपद्मां सुवर्णवर्णां प्रणमामि लक्ष्मीम्। कमलासना पाणिना ललाटे लिखितामक्षरपङ्क्तिमस्य जन्तो परिमार्जय मातरङ्घ्रिणाते धनिकद्वारनिवासदुःखदोग्रीम् अम्बोरुहं जन्मगृहं भवत्य वक्षस्थलं भर्तृगृहं मुरारे कारुण्यतः कल्पयः पद्मवासे लीलागृहं मे हृदयारविन्दं स्तुवन्ति ये स्तुतिभिरभूभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणादिका गुरुतरभाग्यभाजिनो भवन्ति ते भुवि बुधभाविताशय सुवर्णधारास्तोत्रं यः शङ्कराचार्यनिर्मितं त्रिसन्ध्यं यः पठेन्नित्यं सक्कुबेरसमो भवेत् इति श्रीमत्शङ्करभगवत्कृतं कनकधारास्तोत्रं सम्पूर्णम्।